स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगादभेषजम् शन्नो अस्तु भवते शञ्चतुष्पदे ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनामधीतमस्तुमाविद्विषावहै ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदम् विश्वतत्परमान् नित्यं विश्वं नारायणं हरिं विश्वमेवेदं पुरसस्तद्विश्वपदेवते तदं विश्वास्तं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरो ध्यानाभ्यानं नारायणः परः नित्यनित्यजगत्सर्वं दृश्यते श्रूयते विवा अंतर्धैर्यं सर्वं व्याप्य नारायणस्थितः अनन्तं वें करुणं समुद्रेकं विश्वशम्भुं पद्मगोदावरेगानुवृत्याभुधवम् अथो दृष्ट्यामृत्यान्ते नाभ्यां वरतिष्ठते ज्वालमालाकुलं भाने